अथ 57 सर्गः। ततः सन्तप्तहृदयः स्मरन्निग्रहमात्मनः विनिश्वस्य कृतवैरो महात्मना स दक्षिणाम् दिशम् गत्वा महिष्या सह राघव तताप परमम् घोरम् विश्वामित्रो महातपाः फलमूलाशनोदान्तश्चचार परमम् तपः अथास्य जज्ञिरे पुत्राः सत्कधर्मपरायणाः हविष्पन्दो मधुष्पन्दो दृढनेत्रो महारथः पूर्णे वर्षसहस्रे तु ब्रह्मा लोकपितामहः अब्रवीन्मधुरम् वाक्यम् विश्वामित्रम् तपोधनम् जिता राजर्षिलोकास्ते तपसा कुशिकात्मजा अनेन तपसा त्वाम् हि राजर्षिरिति विद्महे एवमुक्त्वा महातेजा जगाम सह दैवतैः त्रिविष्टपम् ब्रह्मलोकम् लोकानाम् परमेश्वरः विश्वामित्रोऽपि तच्छ्रुत्वा ह्रिया किञ्चिदवाङ्मुखः दुःखेन महताविष्टः समन्युरिदमब्रवीत् तपश्च सुमहत्तप्तम् राजर्षिरिति माम् विदुः देवाः सर्षिगणाः सर्वे नास्ति मन्ये तपः फलम् एवम् निश्चित्य मनसा भूय एव महातपाः तपश्चचार धर्मात्मा काकुत्स्थ परमात्मवान् एतस्मिन्नेव काले तु सत्यवादी जितेन्द्रियः त्रिशङ्कुरिति विख्यात इक्ष्वाकुकुलवर्धनः तस्य बुद्धिः समुत्पन्ना यजेयमिति राघव गच्छेयम् स्वशरीरेण देवतानाम् पराम् गतिम् वसिष्ठम् स समाहूय कथयामास चिन्तितम् अशक्यमिति चाप्युक्तो वसिष्ठेन महात्मना प्रत्याख्यातो वसिष्ठेन स ययौ दक्षिणाम् दिशम् ततस्तत्कर्म सिद्ध्यर्थम् पुत्रांस्तस्य गतो नृपः वासिष्ठा दीर्घतपसस्तपो यत्र हिते पिरे त्रिशङ्कस्तु महातेजाः 100 परमभास्वरम् वसिष्ठपुत्रान् ददृशे तप्यमानान् मनस्विनः सोऽभिगम्य महात्मानः सर्वानेव गुरोः सुतान् अभिवाद्यानुपूर्वेण ह्रिया किञ्चिदवाङ्मुखः अब्रवीत् स महात्मानः सर्वानेव कृताञ्जलिः शरणम् वः प्रपन्नोऽहम् शरण्याच्छरणम् गतः प्रत्याख्यातो हि भद्रम् वो वसिष्ठेन महात्मना यष्टुकामो महायज्ञम् तदनुज्ञातुमर्हथा गुरुपुत्रानहम् सर्वान् नमस्कृत्य प्रसादये शिरसा प्रणतो याचे ब्राह्मणांस्तपसि स्थितान् ते माम् भवन्तः सिद्ध्यर्थम् याजयन्तु समाहिताः सशरीरो यथाहम् वै देवलोकमवाप्नुयाम् प्रत्याख्यातो वसिष्ठेन गतिमन्यान् तपोधनाः गुरुपुत्रानृते सर्वान्नाहम् पश्यामि काञ्चन इक्ष्वाकूणाम् हि सर्वेषाम् पुरोधाः परमागतिः तस्मादनन्तरम् सर्वे भवन्तो दैवतम् मम इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 57 सर्गः।